इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सुरेश चंद शर्मा। आदौ मुख्य वार्ताः। राष्ट्रपतिः रामनाथ कोविन्दः अद्य शिमलायां हिमाचल प्रदेश विधानसभायाः विशेष सत्रं सम्बोधयिष्यति। प्रधानमंत्री नरेन्द्र मोदी अद्य संघाई सहयोग संगठनस्य राष्ट्राध्यक्षणां परिषदः एकविंशम् उपवेशनम् अदृश्य श्रव्य परान्तर्जालीय माध्यमेन सम्बोधयिष्यति। प्रधानमन्त्रिणः श्रीनरेन्द्र मोदिनः अद्य एकसप्ततितमः जन्मदिवसः अस्ति। आकाशवाण्या अपि अग्रिमेषु दिवसेषु विभिन्नक्षेत्रेषु प्रधानमन्त्रिणः मोदिनः योगदानं प्रस्तोष्यते। वित्तमंत्री निर्मला सीतारमणः अद्य लखनऊ नगरे वस्तु सेवा कर परिषदः पञ्चचत्वारिंशत्तमोपवेशनस्य अध्यक्षतां करिष्यति। अपि च राष्ट्रव्यापी सूच्यौषधाभियानान्तर्गतं देशे साम्प्रतं यावत् सप्तसप्तति कोटितोप्यधिकानि कोरोना सूच्यौषधानि वितरितानि सन्ति। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य राष्ट्रं ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकृत्य सुरक्षिताः भवन्तु। मुखावरकं सन्धारयन्तु, सामाजिक दूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानतापि। अथ वार्ताः विस्तरेण। राष्ट्रपतिः रामनाथ कोविन्दः अद्य शिमलायां हिमाचल प्रदेश विधानसभायाः विशेष सत्रं सम्बोधयिष्यति। पूर्व राष्ट्रपतेः एपीजे अब्दुल कलामस्य, प्रणव मुखर्जीस्य अनन्तरं राज्य विधानसभा सम्बोधक रूपेण राष्ट्रपतिः रामनाथ कोविन्दः तृतीयः राष्ट्रपतिः भविष्यति। वार्ताहर सूचनानुसारेण हिमाचल प्रदेशस्य राज्यस्य स्वर्ण जयन्त्युपलक्ष्ये समायोजिष्यमाणाया विधानसभा विशेष सत्राय पूर्व मुख्यमंत्री सहिताः राज्यस्य वर्तमान विधायकाः पूर्व विधायकाश्च आमन्त्रिताः सन्ति। अस्माकं वार्ताहराः संसूचितवन्त राष्ट्रपतिः रामनाथ कोविन्दः हिमाचल प्रदेशस्य चतुर्दिवसीय यात्रायां शिमलां सम्प्राप्तः। राज्यपालवर्येण राजेन्द्र विश्वनाथ अधिकरेण, मुख्यमन्त्रिणा जयराम ठाकुरेण, विधानसभाध्यक्षेण विपिन परमणेन सहितै वरिष्ठाधिकारिभिः राष्ट्रपतेः स्वागतं कृतम्। दूरदर्शन आकाशवाणीभ्यां राष्ट्रपतेः अभिभाषणस्य साक्षात् प्रसारणं भविष्यति। प्रधानमंत्री नरेन्द्र मोदी अद्य संघाई सहयोग संगठनस्य राष्ट्राध्यक्षाणां परिषदः एकविंशम् उपवेशनं दृश्य श्रव्य परान्तर्जालीय माध्यमेन सम्बोधयिष्यति। संघाई सहयोग संगठनस्य राष्ट्राध्यक्षाणां परिषदः एकविंशम् उपवेशनम् अद्य तजाकिस्तानस्य राजधान्यां दुशाम्बे नगर्यां भविष्यति। एतद् उपवेशनं दृश्य श्रव्य परान्तर्जालीय माध्यमेन समायोजयिष्यते। प्रधानमंत्री नरेन्द्र मोदी शिखर सम्मेलनस्य पूर्ण सत्रं आभासीय माध्यमेन सम्बोधयिष्यति। भारतीय प्रतिनिधि मण्डलस्य नेतृत्वं विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः विधास्यति। विदेश मन्त्रालयेन विज्ञापितं यत् एतस्य सम्मेलनस्य उद्देश्यं विगत द्विदशकयोः उपलब्धीन सममेव भविष्ये सदस्य देशानां पारस्परिक सहयोगं चाभिलक्ष्य भविष्यति। प्रधानमन्त्रिणः नरेन्द्र मोदिनः अद्य एकसप्ततितमः जन्मदिवसः अस्ति। एषः श्रीमोदिनः द्विदशकयोः मुख्यमन्त्रिणः प्रधानमन्त्रिणश्च रूपे सुशासनाय समर्पणस्य अवसरो वर्तते। आकाशवाण्यापि अग्रिमेषु दिवसेषु विभिन्नक्षेत्रेषु प्रधानमन्त्रिणः मोदिनः योगदानं प्रस्तोष्यते। वित्तमंत्री निर्मला सीतारमणः अद्य लखनऊ नगरे वस्तु सेवा कर परिषदः पञ्चचत्वारिंशत्तमोपवेशनस्य अध्यक्षतां विधास्यति। महामार्याः अनन्तरं एतद् प्रथमं उपवेशनं यत् आभासीय माध्यमं विना एव समायोजयिष्यते। अन्ते च राष्ट्रव्यापी सूच्यौषधाभियानान्तर्गतं देशे साम्प्रतं यावत् सप्तसप्तति कोटितोप्यधिकानि कोरोना प्रतिरोधी सूच्यौषधानि वितरितानि सन्ति। केन्द्रीय स्वास्थ्य मन्त्रालयेन विज्ञापितं यत् गतदिने देशे 11,75,000,000 कोरोना प्रतिरोधी सूच्यौषधानि जनेभ्यः प्रदत्तानि सन्ति। इति वार्ताः।